वासुदेवाय जन्माद्यस्य जठूर्नयादितरतश्चार्थीसविज्ञस्वराट् तेने ब्रह्महृदाय आदिकमयी मय्यन्ति यस्सूरय तेजवारिमृदां यथा विनिमयो यत्र त्रिसर्गं मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोज्झितकैतवयत्र परमनिर्मत्सराणां सदां वेद्यं वास्तववस्तुमत्र शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महापुराणे किं वा परैरीश्वरं सद्यहृद्यवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तत्क्षणा निगमकल्पतरोर्गलितं फलमिदं सुखमुखाद्रवसं द्रवमितासवसंयुतं पीबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका नैमिषी निमिषच्छेत्री ऋषयो शौनकादय सत्रं सर्गाय लोकाय सहस्रं सममासतः स एकदा तु मुनयो प्रातर्हूतहुताग्नय सत्कृतं सुतमासिनं प्रपच्छुरिदमादरा तया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यपधीतानि धर्मशस्त्राणि जान्नुता यानि वेदवेदां श्रेष्ठ भगवान् बादरायण अन्ये च मुनयो सूत परावरो विदो विदु वेद्यन्तं सौमतदसर्वं तत्ततस्तदनुग्रहात् ब्रूयो स्निग्धस्य शिष्यस्य गिरवो गुह्यमप्लुतं तत्र तत्रान्यसाजुष्मन् भवता यद्विनिश्चितं पुंसामेकान्तश्रेयस्तं न संसितुमर्हसि प्रायेणाल्पयायुषौ सभ्यकलावस्मिन् युगे जना मन्दासु मन्दमतयो मन्दभाग्या जुपद्रतां भूरिणि भूरि कर्माणि श्रोतव्यानि विभागश अतः साधु तजस्सारं समुद्धृत्या मनीषया ब्रूहि भद्राय भूतानां येनात्मा सुप्रसीदति श्रुतजानासि भद्रं ते भगवान् सात्वताङ्पति देवक्यां वसुदेवस्य जातजस्य चिकीर्षया तन्या शुश्रूषमाणानां रहस्याङ्गानुवर्णितं यस्यावतारभूतानां क्षेमाय च भवाय च आपन्नसंस्थितिं घोरां जन्याम विवशो गृह्णन् ततः सद्य विमोच्यति यद्विभेति स्वयं भयम् को वा भगवतस्तस्य पुण्यश्लोककर्मणां शुद्धिकाम न शून्या
जसो कलिपलामहम् तस्य कर्मानुदाराणि परिगीतानि शूरिभिः ब्रूहीण सद्दधानानां लीलया दधतकलां तथा सा हि हरे धीमन् नवतारकथा शुभां लीला विदधतस्सैरं ईश्वरस्य आत्ममाययाम् वयं तु न विधिभ्याम् उत्तमश्लोकविक्रमे यदिच्छन्नतां रसज्ञानां साधु स्वादु पदे पदे कृतवान् किल कर्माणि सह रामेण केशवाम् अतिमत्तानि भगवान् गूढकपटमानसम् कलिमागतमागाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसिना दीर्घसत्रेण कथायां सक्षणा हरि तङ्ना संसर्षितो धात्रं दुस्तरङ्गे स्थिते सतां कलिं सप्तहरं पुंसां कर्णधारयिवान्नवम् बृहिजोगेश्वरे कृष्णे ब्रह्मण्ये धर्मपरमणि शाङ्काष्ठामधुनोऽपीते धर्मकं शरणं गताः व्यासोवाच इति सम्प्रश्नसंहृष्टो विप्राणां रोमहर्षणि कृति प्रतिपज्या वचस्तेषां प्रवक्तम् उपचक्रमे जं प्रभजन्तमनुपेतमपेतकृत्यं द्वैपायन विरहकातरया जुहाव पुत्रेति तन्मयतया. These doors should be closed, and after dressing, then they're closing this. Putreti tanmayataya tarvobhinedu tang sarvabhutaridam manimanatosmi. यस्यानुभावमखिलश्रुतिसार्मिकं मध्यात्मदीपमतिथितीर्जतां तमोन्नं संसारिणां करुणया पुराणगह्यं तं व्याससूनम् उपजामि गुरुं मुनीनाम्. नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये. मुनयो साधुपृष्ठोऽहं भवद्भिलोकमङ्गलं यत्कृतः कृष्णसंप्रश्नो जीनात्मा सुप्रसीदति. स वै पुंसां परो धर्म जतो भक्तिरधो खजे ओहि तो क्या प्रतिहता जयात्मा सुप्रसीदति. वासुदेवे भगवते भक्ति योग प्रयोजितः जनयत्यासु वैराग्यं ज्ञानं च जादहैतुकम्. धर्मसनुष्ठितपुंसां विचक्षेण कथासु च नोत्पादयेद्रतिं यदि समैव हि केवलम्. धर्मस्य ज्ञापवर्गस्य
नार्थोत्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामलाभाय हि स्मृता कामस्य नेन्द्रियप्रीति लाभुजीवेत जावता जीवस्य तत्त्वजिज्ञासा नार्थजस्वेह कर्मभिः वदन्ति तत्तत्त्वविदस्तत्यं जज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानीति शब्दति तत्सद्दधानमुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अतः पुंविदिजश्रेष्ठा वर्णाश्रमविभागश सानुष्ठितस्य धर्मस्य संसिद्धि हरितोषणम् तस्मादेकेन मनसा भगवान् सात्वताङ्गपतिः श्रोतव्य कीर्तितव्यश्च ध्येय पूज्यश्च नित्यदा जदुनुध्यासिना युक्त्या कर्मग्रन्थि निबन्धनं छिन्दन्ति कोविदास्तस्य को न को जात् कथामृतिम् शुश्रूषा सद्दधानस्य वासुदेवे कथारुचिः षण्महासेवया विप्रा पुण्यतीर्थनिसेवना सिन्नतां सकथा कृष्णं पुण्यश्रवणकीर्तनं हृद्यन्तस्थो जवद्राणि विदोनति सताम् नष्टप्राये सभद्रेषु नित्यं भागवत सेवया भगवत्तुत्तमश्लोके भक्तिर्भवति नैष्ठिकी तदा रजस्तमो भावा कामलोभादयश्च जे चेतयेतैरनाभिध्यं सितं सत्ते प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसंगस्य जायते विद्यते हृदयग्रन्थि सिद्धन्ते सर्वसंशया क्षीयन्ते चास्य कर्माणि दृष्टैवात्मनेश्वरे ततो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवती कुर्वन्त्यात्मप्रसादनीम् सत्तं रजस्तमा इति प्रकृते गुणास्तये जुक्त्या परपुरुषैक इहासधत्ते इत्यादये हरिविरिञ्चि हरेति संज्ञा श्रेयांसि तत्र खलु सत्तनो निनांसु पार्थिवाद्दारुण धूमस्तस्मादग्नि श्रीमयं तमसस्तु रजस्तस्मात् सत्तं यद्ब्रह्मदर्शनम् वेदिरे मुनयोथाग्रे भगवन्तं मदोक्षरम् सत्तं विशुद्धं क्षीमायं कल्पन्ते ते नुतानि मुमुक्षवो घोररूपान् हित्याभूतपतिनथा नारायणकला शान्त्या भजन्ति जनसूयवा रजस्तमप्रकृतयो समशीला भजन्ति वै पितृभूतप्रदेशादिं श्रेयसज्जाप्रदेशमम् वासुदेव परावेदा वासुदेव परामखा वासुदेव पराजोगा
वासुदेव पराक्रियां वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्म वासुदेव परागतिः स एव दंश सज्जाग्रे भगवानात्ममायया सदसदृपसायासौ गुणमध्याघ्नौ विभो तया विलासितेषु गुणेषु गुणमानिव अन्तःप्रविष्टया भाते विज्ञानेन विजृम्भिता असौ गुणमयी भावै भूतसक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निविष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष शक्तीनां लोकान् वै लोकभावना लीलावतारानुदतो देवतिर्चं नरा विभु श्रुतोवाच जगृहे पौरसंरूपं भगवान् महदादिभिः सम्भूतं शूरसकलं माधुलोकस्य शिक्षया. We are not performing Jagga. Let it perform Jagga. Gone reading. Begin immediately. Jagri Pura Sangrupam Bhagavan Mahadadivi Sambhutam Surasakala Madhu Lokasya Sikshaya Jasyam Vasi Sayanasya Yoga Nidrang Vitannata नाभिहदाम्बुजादासीत् ब्रह्मा विश्वस्याङ्गपते यस्यामयवौ संस्थानै कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्तमोर्जितम् पश्यन्तदो रूपं मदभ्यचक्षुषां सहस्रपादोरुभुजाननाद्भुतं सहस्रमुत्थं श्रवणाक्षिनासितं सहस्रमौलम्बरकुण्डलोल्लसम् ईतान्नानवताराणां निधानं बीजमव्ययम् जस्यासं शीशंसीन सृज्यन्ते देवचिन्नरादयम् स एषा प्रथमं देव कौमारं सर्वमाश्रिता चचार दुश्चरं ब्रह्मचर्यसखण्डितं द्वितीयं तु भवायासं रसातलगतां महीं उद्धरिष्यन्मुपादत्य जज्ञे सौकरं वपु तृतीयां ऋषिसर्गं वै देवर्षितमुपेतसां तन्त्रं सात्ततं आचस्य नैष्कर्म कर्मणां गजता सूर्ये धर्मकला सर्गे नारायणावृषि भूत्यात्मा पशमोपेता मकरदुश्चरं तपः पंचमा कपिलो नाम सिद्धेश कालो विप्लुतम् पूर्वाचासूरये शांखं तत्ग्राम विनिर्णयम् षष्ठं अत्रिरपट्टं वृत प्राप्तो अनसूयया अन्निक्षी किमलक्ष्याजं प्राहुदा दिव्यभूषिवान् ततः सप्तमायाकुत्य
रुचि यज्ञ अभ्यजायता स जामादै सुरगणैरपात् हायम्बो वानरम् अष्टमे मेरुदिव्यात् नाभिर्जातयुरुक्रमं दर्शयन्वत्मधीराणां सर्वासममपस्कृतम् ऋषिभिः जाचितो भेजे नभवं पार्थिवो बपू दुग्धे मापुषो धीविप्र सेनायं स कुसत्यमां रूपं सजगृहे मासं चाक्षुषो दधि संप्लवे नव्यारोपमहीमप्यामपादेव शतं मनम् शूरासुराणामदधिं मथ्नताङ्गमन्दराचलं दध्रे कमठरूपेण पृष्ठैकादशे विभो धान्नन्तरं द्वादशमं त्रयोदशममिव च अपाय सुरानान्यान् मोहिन्या मोहयन् श्रिया चतुर्दशं नारसिंहं बिभ्रेद्दैत्येन्द्रियभोजितं ददार करजैरुरावीरुकाकटकर्जितं पञ्चदशं वामनकं कृत्यागादद्धरं फलैः पदत्रं जाचमानां प्रत्यादिषु श्रीष्टपम् अवतारे शूरसमे पश्यन् ब्रह्मद्रोहो निपान् श्रीसप्तकृत्ता कुपितो निखत्रामकरन् महीम् ततो सप्तोदशी जात सप्तवत्यां पराशरात् चक्रे वेदोत्तरो शाखा दृष्टा पुंसो अल्पमेधस नरो देवतमापन्यं सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे बीजस्नतः परम् एकोनविंशतितमे विष्णुषु प्राप जन्मनि रामकृष्णाविति भगवान् हरद्भरम् ततः कलौ सम्प्रवृत्ति सन्महाय सुरदृशां बुद्ध्या नाम्नाञ्जनाश्रुत किकिटेषु भविष्यति अथासौ जुगसन्ध्यायां दशसु प्रायेषु राजसु जनिता विष्णु जशसु नामना कल्की जगत्पति अवताराझसंख्येय हरिसत्त निधेद्विजा यथा वीदासिनो कल्या सरसस्सु सहस्रशं ऋषयो मनवो देवा मनुपुत्रा महौजस कला सर्वे हरेरेव सप्रजापतयो स्मृतः एते चांसकलापंस कृष्णस्तु भगवान् स्वयं. Should we recite all the prayers first and then have the fire sacrifice with all the prayers, like we do in initiations, or just start the fire and say Initiation? Well, during initiation we say all the prayers once and then have the fire sacrifice and say the prayers again. Should we do that? No, simply fast. एते चांसकलापंस कृष्णस्तु भगवान् स्वयं इंद्रारी बैकुलं लोकं मृयन्ति जुगे जुगे जन्मगुज्जं भवतो भगवतो
जयेत् प्रयतो नरः सायं प्रातः भक्त्या दुःखग्रामाद् विमुच्यते। एतद्रूपं भगवतो जरूपस्य चिदात्मनः मायागुणैः विरचितं महदादिवीरात्मने। यथा नभस्मेघौ रेणुर्वा पार्थिवो नले एवं दृष्टि दृश्यत्तम् आरोपितम् अबोध्वी। अतः परं जदभक्त्यम् अबूढगुणविंहितम् अदृष्ट्या श्रुतवस्तुत्या सजीव जत्पुनर्भव। यत्रेमि सदसद्रूपे प्रतिसिद्धे संविदा अविद्यात्मनि कृते इति तद्ब्रह्मदर्शनम्। यद्देशो परता देवी माया वै शारदी मतिः सम्पन्ना एवेति विदो महिम्नि से महीपते। एवं जन्मानि कर्माणि जगत्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पते। सबायुधं विश्वो ममोघदीन सृजत्तवत्ततेन सज्जतेऽस्मिन् भूतेषु चान्तर्हितचान् आत्ममन्त्रम् सारभद्गिकं जिघ्रते कृशं गुणेशम्। न चास्य कश्चिन्निपुणेन धातु रवैति जन्तुकमनीषयूति। नामानि रूपाणि मनोवचोभि सन्तन्नतो नट्टचज्जमिवाज्ञां। सवेद धातु पदवीं परस्य दुरन्तबीजशरथाङ्गपाणि। जो ततयानुवृत्त्या भजेत तत्पादसरोजरनक्तम्। जथेदधन्या भगवन्त इत्यं जद्वासुदेवेऽखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूया परिवर्तयुग्रम्। इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकारो भगवान् ऋषि निःश्रीयसायलोकस्य धन्नं शस्ययनं महा। तदिदं ग्राह्यमासं सूतमात्मवताङ्बरम् सर्ववेदेतिहासानां सारं समुद्धृतम्। स तु संसभयामासं महाराजं परीक्षितं प्रायोपविष्टं गङ्गायां परितं परमशिवे। कृष्णे सधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेव पुराणार्को धुनोदितम्। तत्र कीर्त्यतो विप्रा विपर्षि भूरितेजसं अहं चाध्यगमं तत्र निविष्ट सदनुग्रहा।